আমি পারি না, আর পারি না, আমি কেন মরি না। सेवितं कपितजमुपल्चारुभक्षणं उमासुतं सुखविनाशकारकं नमामि विजयम्। ॐ शुभसंश्चै प्रवेशे निर्गमे तथा संग्रामे संकटे च विघ्नस्तस्य न जायते। कविचित्तार्थं सिद्ध्यर्थं पूजितया शिवसुरेश्वरविघ्नस्तस्मै श्रीगणाधिपतये नमः। विद्यारंभे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे च विघ्नस्तस्य न जायते। अभिषेकार्थं सिद्ध्यर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते। प्रसन्नवदनं जय सर्वे शान्ति सर्वदा सर्वकार्येषु नास्ति तेषां भगवान् यत्र योगेश्वरः कृष्णो यत्र पार्थधनुर्धरः तत्र श्रीवीर्यो भूतिर्ध्रुवानिमेत्मं सर्वेषु कार्यारम्भकार्येषु यत्र जनार्दनः। श्रीलक्ष्मीनारायणाभ्यां नमः, श्रीउमामहेश्वराभ्यां नमः, श्रीशशिपुराभ्यां नमः, श्री तैयार है लड़का? लड़का कभी है बोला। हाँ, यही मेरे रवे और तैयार हो गए? कहाँ है? अरे कहाँ जा रहे? चल, हो गया, हो गया, चल। समझी बन गया। ओ पर बैठा ना, ओ पर बैठा, ये लेती है। तो पिवा या स्मृत कुंडिकाक्षा यह भयंकर सूची। धरती में जल आचमन करो, हाथ लगा। ओम पृथ्वी तया धृता लोका देवी तम विष्णुना धृता तम चाधाराय मा देवी पवित्रम कुरु चासनम। हाथ लगा। स्वती प्रदिशा संतुम्यम। ओम विष्णु राजमसि विष्णु सप्तर्भि विष्णु सर्विष वैष्णव धुर्वसी वैष्णव मसी विष्णुवे त्वा। ओम अग्निर्देवता वातोन देवता चंद्रमा देवता वसु देवता रुद्र देवता आदित्य देवता मारुति देवता विश्वे पतिर्देवतेन्द्रो देवता वरुणो देवताः। ओम धौ शांति अंतरिक्ष शांति पृथ्वी शांतिरापा शांतिरोध्या शांति शांतिर्वनस्पत्या शांति विश्वे देवा शांतिर्ब्रह्म शांति सर्व शांति शांतिरेव शांति। विघ्नेश्वर पाद पंकजम। ओम सुमुखश्च एकदन्तस्य कपिलो गजकर्णकलम्बोदरश्च विट्टो विघ्न विनाशो विनायकः धूम्रकेतुगणाध्यक्षो भालचन्द्रो गजाननः। तानि नामानि ह्य पठक्षणो यादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते। ओम भूर्भुवस्व गणेशाम्बिकाभ्यां नमः। ओम शुक्लांबरम धर्म देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्ते सर्वदा सर्वकार्येषु नास्ति तेषां मंगलं तेषां हृदि भगवान मंगलाय तनोहरिय। तदेव लग्नं सुदिनं तदेव तदेव विद्याबलं तदेव बलं ताराबलं चन्द्रबलं तदेव तदेव लक्ष्मीपते स्थितौ गृहं स्मरामि। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्वीर्यो भूतिर्ध्रुवानिमेर्तमम्। सर्वेषु कार्यारंभ कार्येषु यत्र स्त्री भुवनेश्वरः देवादि सन्तु न ब्रह्म साञ्जनार्दन। श्री इष्ट देवताभ्यो नमः, श्री कुल देवताभ्यो नमः, श्री स्थान देवताभ्यो नमः, श्री वास्तु देवताभ्यो नमः, श्री सर्वेभ्यः देवेभ्यो नमः, श्री सर्वेभ्यः ब्राह्मणेभ्यो नमः, देवताय नमः। ओम भूर्भुवस्वः गणेशाम्बिकाभ्यां नमः। गौरी गणेश छौ सागरा सर्वे सप्तदीपा वसुंधरा ऋग्वेदो धजुर्वेदा सामवेदा अथर्वणा अंगैश्च सहिताः सर्वे कल सन्तु समाश्रिताः। हमें ही नवग्रह में ओम गौरी पद्मा सची मेघा सावित्री विजय जय देव सेना स्वधा स्वाहा लोक मातरो माता इष्टि पुष्टि तथा तुष्टि मात्रमना कुल देवता गणेशेनाधिका व्यत्या वृद्धो पूजा तिष्ठतः। ओम भूर्भुवस्व षोडश मातुकाभ्यो नमः। यह गच्छ यह तिष्ठ तोरण में डालकर प्रणाम करो। सहस्राक्षा सहस्रपाद स भूमि सर्वतः पृथ्वी दशांगलम शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगन सदृश्यं मेघवर्णं शुभांगं लक्ष्मीकांतं कमलनयनं योगिर्विद्यानगम्यं वंदे विष्णुभ्यां नमः। समर्पयामि सब में श्रीखंडनम चंदनम दिव्यम गंडाढ्यम सुमनोहरम विलेपनम सुश्रेष्ठ चंदनम प्रतिग्रहताम। सब में कुमकुम कामना दिव्यम कामना काम संभवम कुमकुम इनार्चितो देव गृहाण परमेश्वर। सब में अविरम च गुलालम च हरिद्रादि समन्वितम नाना परिमलम द्रव्यम गृहाण परमेश्वर। सब समेटते थे एक साथ। प्रभु मयानि तानि पुष्पाणि गृहाण परमेश्वर। ओम भूर्भुवस्वः गणेशाम्बिकाभ्यां नमः। गौरी गणेश ओम नवग्रहाय नमः। ओम कलसाय नमः। षोडश मातृकाभ्यां नमः। ओम पृथ्वी देव्य नमः। धरती में दुर्व ओम सुरतान नम्रतान मंगल प्रधानानि संस्थाओं में पूजार्थम गृहाण गणनायकः। ओम भूर्भुवस्वः गणेश नमः। दुर्वांकुरान समर्पयामि। आगे का है मंगा लेते, आगे का है मंगा लेते, कैसे लगा है मंगा लेते। 1 रुपया में ढके छुअन देवे तो जय जोहार जय छत्तीसगढ़ संगवारी हो, बने रहो वीडियो में, लाइक करो सब्सक्राइब करो। वो कथोंगा में और हमार छोटे बहन के सगाई आप मन के गाड़ा गाड़ा बधाई हो। और का के वो कथोंगा में ये सगा है नहीं झुचकारी गई है तो सगा मन में झुचकारी गलती क्षमा करो। वो कथोंगा में हमार समय और हमार सरपंच वाला वीडियो आप मन कैसे लगी कमेंट बॉक्स में बताओ। Good night, thank you, bye bye, tata. बने रहो वीडियो को लाइक करो सब्सक्राइब करो, एक बार फिर टाटा बाय बाय, गुड नाइट।